श्रीगुरुपरम्परायाः श्रीभगवानुवाच इमं पुरस्ते योगं प्रोक्तदानामव्ययम् विवस्वाममैत्राकामनुष्ठाकवे ब्रवीत् एवं फलमवा प्राप्तम् इमं राजर्षयो विदुः सकालेने च महता योगो नष्टपरन्तपा सर्वयं मया तेज्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सकार्येति रहस्यम् एतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म वस्तुतः कथमेताद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्याजानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न वेदेत परन्तप अयोऽपि सन्मनायात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यं एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधान्मयामामुपाश्रितः महोज्ञानतपसा भूतमद्भावमागतः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम भक्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः कर्मणां सिद्धिं यजन्तैः देवताः क्षिपन्निमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया स्पष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽपि जानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः दुष्कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यप्रमोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षशोषुकात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मणः कर्मय पश्यति कर्मणि च कर्मया स बुद्धिमान् मनुष्येषु स युक्ताचस्य कर्मकृत् सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां समाहुः पण्डितं बुधाः कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभ्यवृद्धोऽपि नैव किञ्चित् निराशीरति विद्यात्मा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्र सदात्मसन्तुष्टो द्वन्द्वातीतो विमुत्सरः समसिद्धावसिद्धौ च कृताद्विन निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानादपि कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्मज्ञौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माज्ञावापरे यज्ञं यज्ञो नैवोपयुज्यते श्रोत्रादीनि क्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीनि विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति विज्ञानदीपिते द्रव्ययज्ञासपो यज्ञा योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च यदेव संहितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञामृतभुजो यानि ब्रह्म सनातनम् नायं लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा विदधा ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञा परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदिश्यन्ति ते ज्ञानं ज्ञानि तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डवा येन भूतानि शेषि
क्रमेण गच्छसात्तं यतो मयि अभिधीरसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव विलीनं तद्दरिष्यति यथैकांसि च विद्योऽग्नि भस्मात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मात् कुरुते ततः न ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयमेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धनानश्च समे आत्मा विनश्यति नायं लोकोऽस्ति न परो न सुखमस्ति न रत्नः योगसंन्यस्त कर्माणां ज्ञानसंसिद्ध संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्पूर्णं भ्रष्टं ज्ञानासीनात्मनः चित्तेनं संशयं योगम् आदितोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम